सौन्दर्यलहरी 33 श्लोकम्। स्मरं योनिं लक्ष्मीं त्रिधयमिदमादौ तव मनो नितायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिं गुणनिबद्धाक्षवलया शिवाग्नौ जुग्वन्तः सुरविकृतधाराकुतिशतैः शरीरं त्वं शम्भो शशिमिगिरवक्षोरुगयुगं तवात्मानं मन्ये भगवति नवात्मानमनकम् अदक्षेषक्षेषु जयमुपयशादा प्रणदया स्थितः सम्बन्धो वा समरसपरानन्दपरयोगो मनस्त्वं व्योमत्वं मरुदशिमरुचारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्वबभुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्तं तव न शशिकोटिद्युतितरं परं शम्भुं वन्दे परिमिलितबाष्पं परचितायमाराध्यन् भक्त्या रविचचिचुचीनामभिषये निरालोके लोके निवसति किबालोकभुवने विशुद्धौ देशुद्ध स्फटिकविचतं व्योमजनकं शिवं सेवे देवीमभि शिवसमानव्यवसितां ययोगान्ध्यायान्ध्या शशिकिरणशारुभ्यशरणे विदुधान्तद्वान्ता विलसति सकोरीव जगति समुन्मीलत्सम्पत्कमलमकरन्दैकरसिकं भजेऽहं षत्वं किमपि मगतामानसचरं यदा लाभादष्टादश गुणितविद्या परिणतिः यथा दत्ते दोषात् गुणमखिलमद्यभ्यभय इव तव स्वादिष्टाने कुतभगमदिष्टाय निरतं तमीडे संवर्धं जननि महतीं तां च शमया यदा लोके लोकान् दहति मगसी क्रोधकलिते दयात्राया दृष्टिः चिचिरमुपचारं रजयति धडेत्वन्दं शक्त्यातिमिरबरिबन्धि स्फुरणया स्फुरन्नानारत्नाभरण परिणधेन्द्रधनुषं तव क्षामं मेघं कमभिमणिपूरैकचरणं निषेवे वर्षन्तं हरमिकिरदप्तं त्रिभुवनं धवाधारे मूले शकसमयया लाशभरया नवात्मानं मन्ये नवरसमहाधाण्डवनटम् उपाभ्यां येधाभ्याम् उदयविदमुत्तेज्य दयया शरणाधाभ्यां जज्ञे जनकजननीमज्जगदिदम्। ओम श्री मात्रे नमः। आदिपराशक्ति माता की जय। कामाक्षी माता की जय।